कंसोत्तनारदगिरा व्रजवासिनं त्वाम् आकण्यदीर्णहृदयः सहि गान्धिनेयम् आहूय कार्मुकमखच्चलतो भवन्तम् आनेतुं येन महिनो दहिनाथ शायिन् अक्रूर एष भवदङ्घ्रि परश्चिराय त्वद्दर्शनाक्षममना क्षितिपालभीत्याम् तस्याज्ञयैव पुनरीक्षितुम् उद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रतेन सुकृति भवतो निवासं गच्छन् मनोरथगणां स्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्याद् इत्थं विनाय स भवन् मयमेव मार्गम् भूयक्रमादपि विशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्नवन्दत भवद् विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजनाहि तदापि जाता एवं तु भक्तितरला विरलः परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवन सन्निधिमन्वयासीत् तावत् ददर्श पशुदोग विलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रज वन्तमन्तः ब्रह्मानुभूतिरसिन्धुं विवोत्वमन्तं सायन्तनाप्लवविशेष विविक्तगात्रौ द्वौपीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषण चारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूरात्रतात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिम् अतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोथ गृहं दिनेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेश कथां निवेद्य नानाकथापिरिह तेन निशामनैषीः चन्द्रागृहे किमुद चन्द्रभगा गृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तोत् विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशि मरुत्पुरनाथपायाः।